अत्र पारिभाषिक वृद्धशब्दस्य ग्रहणं न करणीयम् इति। किमर्थं? भाष्ये वृद्धशब्दस्यैव उदाहरणात्, भाष्ये वृद्धशब्दः एव उदाहरणरूपेण दत्तमस्ति। तेन कारणेन अत्र यदि वृद्ध शब्दस्य पारिभाषिकशब्दस्य ग्रहणं यदि करोति तर्हि वृद्धशब्दस्यैव ग्रहणं करणीयमिति नास्ति, अन्यशब्दाः अपि स्वीकर्तुं शक्नुवन्ति। तेन अत्र केवलं वृद्धशब्दः एव इति। तर्हि वृद्धानां समूहः वार्धकम्। वृद्धशब्दः, वृद्धशब्दात् पुञ्प्रत्ययः वुञ्प्रत्ययः तो अकादेशः वृद्ध अक आदिवृद्धि वार्ध इति भवति। वार्ध वार्ध अक वार्धकम् इति रूपं भवति। अग्रिमं किमस्ति? केदाराद्यञ्च इति वार्तिकं सूत्रं। केदारात् केदारादाद्यञ्च केदाराद् अन्य च इति पदच्छेदः। केदाराद् क्षम्यतां केदाराद्यञ् यञ् प्रत्ययः। केदाराद् यञ् अन्य नास्ति, यञ् प्रत्ययः। केदाराद् यञ् च। केदार शब्दः क्षेत्रं, क्षेत्रम् इत्यर्थे केदारभू केदारम् इति। केदारं नाम कृषिक्षेत्रं केदारं। केदारात् किं भवति? यञ् च इति चकारग्रहणेन पूर्वसूत्रात् वुञ् इत्यपि अनुवर्तते। चकारग्रहणमस्ति सूत्रे, सूत्रे चकारग्रहणात् किं ज्ञातव्यं? पूर्वसूत्रात् वुञ् इति च अनुवर्तते। तर्हि केदारशब्दात् समूहम् इत्यर्थे यञ् प्रत्ययः च भवति, वुञ् प्रत्ययः च भवति, प्रत्ययद्वयम्। केदारशब्दात् समूहार्थे किं किं भवति? यञ् प्रत्ययः अपि भवति, यञ् प्रत्ययः अपि भवति, अन्य वुञ् प्रत्ययः अपि भवति। तर्हि यञ् प्रत्यये कैदार्यम् इति रूपं, वुञ् प्रत्यये कैदारकम् इति रूपम्। कैदारकम् इति रूपं भवति। केदारशब्दः केदाराणां समूहः इति अस्ति। तर्हि सूत्रार्थः स्पष्टः। मुञ् तस्य समूहः तद्धिताः ज्ञाप्रातिपदिकप्रत्ययः परश्च एतत्सर्वं तत्रापि भवति। सूत्रार्थः स्पष्टः इति कृत्वा आचार्यः सूत्रार्थं विशेषतया न उक्तवान्। केदारशब्दात् सस्य समूहः इत्यर्थे यञ् प्रत्ययः भवति, चकारात् चकारबलेन वुञ् प्रत्ययश्च स्यात् इत्यर्थः। केदाराणां समूहः इति विग्रहः। केदाराणां समूहः इति विग्रहः। केदारशब्दात् यञ्, केदार यञ्, ञकारः इत्, आदिवृद्धि कैदार या, कैदार या, यस्येति च इति अकारलोपः, कैदार अ य, कैदार्य, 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 सुप्रत्यये सुप्रत्यये अमादेशे पूर्वरूपे कैदार्यम् इति रूपं भवति। केदारशब्दात् यदि वुञ् प्रत्ययः भवति चेत् कैदारकम् इति रूपं भवति। कैदारकं केदार वु, केदार वु, केदार वु इति स्थिते अकादेशः युवोरनाकौ इति अकादेशः केदार अक
आदिवृद्धि कैदार अक यस्यति च इति कैदार कैदा कैदारकं करेक्ट कैदार अकं कैदार गणिकाया यञ् वक्तव्यम् इति एकं वार्तिकं तत्र गणिकानां समूहः गणिकानां समूहः इत्यर्थे गणिकाः वेश्यास्त्रियः गणिकानां समूहः इत्यर्थे गणिका शब्दादपि किं भवति यञ् प्रत्ययः स्यात् इति वार्तिकं गणिकायाः यञ् वक्तव्यम् इति गणिकानां समूहः इति यञ् ग्रहणात् वुञो निवृत्तिः अत्र वार्तिके यञ् ग्रहणं कृतमस्ति तेन कारणेन अत्र वुञ् निवृत्ति वुञ् नास्ति कारणम् एतस्य सूत्रेण सह आगतं वार्तिकं सूत्रे तु यञ् प्रत्ययः अपि विहितः अस्ति वुञ् प्रत्ययः अपि विहितः अस्ति परन्तु अस्मिन् वार्तिके किं नास्ति वार्तिके तु यञ् गृह्यते वुञ् नास्ति किमर्थं वार्तिके गणिकाया यञ् वार्तिके यञ् ग्रहणात् वुञः निवृत्तिः वुञ् नास्ति तर्हि गणिकानां समूहः गाणिक्यम् इति शब्दः गाणिक्यम् गणिकानां समूहः इति गणिका इति शब्दः यञ् प्रत्ययः गणिका यञ् यकार इत् आदिवृद्धि गाणिका या यस्यति च इति आकारलोपः गाणिका इत्यस्य आकारलोपः तर्हि गाणिक गाणिक या गाणिक्य गाणिक्य इति प्रातिपदिकं गाणिक्य इति प्रातिपदिकात् सुप्रत्यये अमादेशे पूर्वरूपे गाणिक्यम् इति रूपं भवति ठञ्यकवचिनश्च इति अग्रिमं सूत्रम् ठञ्यकवचिनश्च ठञ्यकवचिनश्च इति अग्रिमं सूत्रम् ठञ्यकवनिचश्च तत्र किमस्ति कवचिन् शब्दात् केदार शब्दात् च समूहे अर्थे ठञ् स्यात् इति सूत्रार्थः तत्र कवचिन् शब्दः अस्ति एव सूत्रे चकारग्रहणेन केदार शब्दः अपि स्वीकरणीयः केदारादपीति केदारादपीति चकारग्रहणात् ठञ् कवचिनश्च ठञ् कवचिनः इति त्रिपदं सूत्रम् ठञ् कवचिनः च तस्य समूहः इति अधिकारः तथिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च च इति ग्रहणमस्ति सूत्रे चकार मूलसूत्रे चकारग्रहणं चकारग्रहणात् केदार शब्दादपि इत्यर्थः स्वीकरणीयः केदारादपि केदारादपि इत्युक्ते कवचिन् शब्दात् केदार शब्दात् च समूहार्थे कः प्रत्ययः भवति ठञ् प्रत्ययः भवति ठञ् प्रत्ययः भवति इत्यर्थः मनोरमा मनोरमायामस्ति ठञ् कवचिनश्च केदारादपीति कवचिन् शब्दात् केदार शब्दात् च समूहे ठञ् स्यात् इत्यर्थः सूत्रार्थः मनोरमायां स्पष्टं किमस्ति कवचिन् शब्दात् केदार शब्दात् च समूहे अर्थे ठञ् प्रत्ययः स्यात् इत्यर्थः कावचिकम् इति उदाहरणं कावचिकम् कवचिनः कवचिनां समूहः कवचिनः इति कवचधारिणः कवचिनः इत्युक्ते कवचधारिणः ये युद्धक्षेत्रं प्रति गच्छन्ति कवचादिकम् इदानीं वयमपि कवचादिकं धृत्वा गच्छामः खलु मास्क् इत्यादिकं तादृश कवचधारिणः तर्हि युद्धक्षेत्रं प्रति गच्छन्ति ते कवचादिकं धरन्ति तर्हि तादृशः कवचिनः तर्हि कवचिनां समूहः इत्यर्थे
मूलशब्दः कवचिन् कवचिन् शब्दात् ठप् प्रत्ययः कवचिन् शब्दात् ठ कवचिन् शब्दात् अनेन सूत्रेण ठप् प्रत्ययः कवचिन् ठ ठस्य इकः इति इकादेशः ठस्य इकः इति इकादेशः कवचिन् इक कवचिन् इक कवचिन् इक आदिवृद्धि कावचिन् इक टिलोपः टिलोपः भवति चेत् किं भवति कावच इक कावचिक कावच इक कावचिक इत्युक्ते कवचिनां समूहः इत्यर्थे कावचिकम् इति शब्दः कावचिकम् केदारशब्दः अपि अत्र अस्ति केदारशब्दः अस्ति इति कृत्वा तस्मात् लिट्ठञ् प्रत्ययः भवति चेत् कैदारिकम् इति शब्दः सः शब्दः कैदारिकम् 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 केदाराणां समूहः केदारशब्दः केदार ठसिकः इकादेशः केदार इक आदिवृद्धि कैदार इक आदिवृद्धि कैदार इक यस्यति चैत्य हकारलोपः कैदार इक कैदारिक ब्राह्मण मानव बाडवाद्यन् किमस्ति ब्राह्मण मानव बाडवाद् यन् इति द्विपदं सूत्रम् ब्राह्मण मानव बाडवाद् यन् यन् प्रत्यय विधायकं सूत्रं तस्य समूहः अधिकारः तस्य समूहः इत्यर्थे के शब्दाः ब्राह्मण मानव वाडव शब्देभ्यः तस्य समूहः इत्यर्थे यन् प्रत्ययः स्यात् यन् प्रत्ययः ब्राह्मण मानव वाडव त्रयः शब्दाः त्रीणां शब्दानां समूहार्थे यन् प्रत्ययः भवति ब्राह्मणानां मानवानां वाडवानां च समूह इति विग्रहः पश्यतु ब्राह्मणानां मानवानां वाडवानां च समूहः इति विग्रहः मानवः नाम मनोः अपत्यं मानवः अणि अण्परे तस्य नत्वं तत्र तस्य शब्दस्य निष्पत्तिविषयकम् एकं कारिकां तत्र अस्ति अपत्ये कुत्सिते मूढे मनोरौत्सर्गिकः स्मृतः नकारस्य च मूर्धन्य तेन सिद्ध्यति मानवः इति अपत्ये कुत्सिते मूढे मनोः औत्सर्गिकः अण् मनोः मनुशब्दात् औत्सर्गिकः अण् भवति इति नकारस्य च मूर्धन्य तेन सिद्ध्यति मानवः इति तत्र किमस्ति मनोः जातौ अन्यतौ शुक्ष इति सूत्रे भाष्ये अस्ति अस्तु तद् तावदेव अधिकं न चिन्तयामि ब्राह्मण्यम् इति शब्दः ब्राह्मण्यं ब्राह्मणानां समूहः इत्यर्थे ब्राह्मण्यम् इति शब्दः ब्राह्मण शब्दात् यन् ब्राह्मण शब्दात् यन् य अवशिष्यते
ब्राह्मणाय यस्येति च इति अकारलोपः तर्हि ब्राह्मणय ब्राह्मण्य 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 इति शब्दः तत्र किमपि वक्तव्यं नास्ति सुप्रत्यय आदेशे पूर्वरूपे ब्राह्मण्यं माणव्यं माणवः इति ब्रह्मचारी इत्यर्थः माणवः मानव शब्दात् मनु शब्दः मनु शब्दात् अण् प्रत्ययः भवति मनु आ और गुणः इति गुणः मनो आ अवादेशः मानव नकारस्य नत्वं मानव मनोः अपत्यम् इत्यर्थे मानव इति शब्दः तत्पूर्वम् अहम् उक्तवान् अपत्ये कुत्सिते मूढे अपत्यार्थे कुत्सितार्थे मूढे अर्थे मनोः औत्सर्गिकः अण् स्मृतः नकारस्य च मूर्धन्यादेशः भवति तेन सिद्ध्यति मानवः इति भाष्यम् कस्मिन् सूत्रे भाष्ये मनोर्जातावन्यतौ शुक्च इति सूत्रे भाष्ये अस्ति तदाधारेण मनोः अपत्यम् इत्यर्थे मानवः इति शब्दः मानवानां समूहः इत्यर्थे मानवानां समूहः इत्यर्थे मानव शब्दात् यन् यन् प्रत्ययः नकारस्य लोपः मानव य यस्येति च इति अकारलोपः मानव य मानव्य सुप्रत्यये अमादेशे पूर्वरूपे मानव्यम् इति वाडव्यम् इति अपरः शब्दः वाडव्यम् वडवानां समूहः वाडवानां समूहः वाडव्यम् अस्ति वाडवाः वाडवाः वत्साः वत्साः वाडवाः बचड़ा वाडवानां वाडवाः इति वत्सः वाडवानां समूहः इति वाडवानां समूहः इति वाडव शब्दात् यन् वाडव य यस्येति च इति अकारलोपः वाडव य वाडव्य वाडव्य वाडव्यम् इति रूपं भवति तत्र एकं वार्तिकमस्ति पृष्ठाद् उपसंख्यानम् इति पृष्ठाद् उपसंख्यानम् इति वार्तिकमस्ति यन् प्रत्यय विधायकं वार्तिकं यनः इति शेषः तत्र किमस्ति पृष्ठशब्दः पृष्ठशब्दात् समूहार्थे यन् प्रत्ययः स्यात् पृष्ठ इति षडहः पृष्ठ इति तस्य शब्दस्य अर्थः अस्ति षडहः षड्दिनात्मक तत्र पृष्ठो नामक स्तोत्र षट्कम् अस्ति तस्य पृष्ठ इति व्यवह्रियते वैदिकः व्यवहारिकः शब्दः वैदिक व्यवहारिकः शब्दः अस्ति एषः षण्णाम् अह्नां समाहारः षडहः पृष्ट्यः षडहः इति वदति पृष्ट्यः षडहः षण्णाम् अन्नां समाहारः समाहारे द्विगु तत्र केचन स्तोत्राणि सन्ति कानिचन स्तोत्राणि सन्ति तत्र किं किं रथन्तर बृहत् वैरूप वैराज शाक्वर रैवत एतेषां स्तोत्राणां समाहारः अस्ति पृष्ठ इति वैदिकः विषयः षडहः इत्युच्यते
तर्हि तैः सम्बन्धितदिनानि तद् पृष्ठ इत्युच्यते। एतद् 6 दिनेभ्यः पूर्णं भवति, एकदिनं न करोति, 6 दिनेभ्यः पूर्णं भवति। तत् किं? तत्र प्रथमदिवसे रथन्तरस्तोत्रं, द्वितीयदिवसे बृहत्, तृतीयदिवसे वैरूप, चतुर्थे वैराज, पंचमे शाक्वर, षष्ठे रैवत इति षण्णाम् अन्नानां समाहारः षडः इति। तर्हि तस्य समूहः, तर्हि तद् पृष्ठ इत्युच्यते। तस्य अस्ति पृष्ठाख्यस्तोत्राणि, तत्र मनोरमायां पश्य। रथन्तर, बृहत्, वैरूप, वैराज, शाक्वर, दैवताख्यानि षड् पृष्ठाख्यस्तोत्राणि। तद्युक्तान्यहानि अहानि, अर्थात् एतैः स्तोत्रैः युक्तानि अहानि लक्षणया किं वदति? पृष्ठानि, तेषां समूहः इति। पृष्ठानि तेषां समूहः। तर्हि पृष्ठ इति शब्दः, पृष्ठशब्दात् किं भवति? पृष्ठशब्दात् यन् इति प्रत्ययः भवति। पृष्ठ यन्, पृष्ठ यन् इति प्रत्ययः भवति। तर्हि नकारस्य लोपः, पृष्ठ य, यस्य इति च इति अकारलोपः, पृष्ठ्य य, पृष्ठ्य। पृष्ठ्यः इति पुल्लिङ्गशब्दः, पृष्ठ्यः इति पुल्लिङ्गशब्दः अत्र अस्ति। पृष्ठ्यः इति तदेव पृष्ठात् उपसंख्यानम् इति वार्तिकम्। तत्र पृष्ठ्यं पुल्लिङ्ग पृष्ठ्यं, पृष्ठ्यमित्येव अत्र दत्तमस्ति। अस्तु, ग्रामजनबन्धुभ्यः तल्, तल् इति प्रत्ययः, तल्, ग्रामजनबन्धुभ्यस्तल् इति सूत्रम्। ग्रामजनबन्धुभ्यस्तल्, तर्हि द्विपदं सूत्रं, ग्रामजनबन्धुभ्यः तल् इति द्विपदं सूत्रम्। पूर्ववत् सर्वं तस्य समूहः, तद्धिताः, ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वं तत्र अधिकारः। समूहार्थे ग्रामाणां, जनानां, बन्धूनां च समूहः इति विग्रहः। पश्यतु मनोरमा, ग्रामाणां, जनानां, बन्धूनां च समूहः इति विग्रहः। तलन्तानां स्त्रीत्वं लोकात् इति। यदि तल् प्रत्ययान्तः शब्दः भवति चेत् तस्य स्त्रीलिङ्गे व्यवहारः भवति। तलन्तानां स्त्रीत्वं लोकात्, तलन्तं स्त्रियाम् इति लिङ्गानुशासनसूत्राच्च। लिङ्गानुशासनग्रन्थे लिङ्गानुशासने स्पष्टमुक्तं किं? ये तलन्त शब्दाः भवन्ति, तल् प्रत्ययान्त शब्दाः भवन्ति, तेषां स्त्रीत्वं भवति, इत्युक्ते स्त्रीलिङ्गे तेषां शब्दानां व्यवहारः भवति इति। तेन कारणेन बन्धूनां समूहः बन्धुता, गजानां समूहः, जनानां समूहः जनता, ग्रामाणां समूहः ग्रामता इति स्त्रीलिङ्गे भवति। तर्हि तत्र प्रथमम् उदाहरणमस्ति ग्रामता। ग्रामाणां समूहः इत्यर्थे ग्रामाणां समूहः इत्यर्थे ग्रामशब्दात् तल् लकारः इत्संज्ञकः ग्रामता, ग्रामता इति भवति। ग्रामता अजाद्यदष्टाप्, अजाद्यदष्टाप् इति टाप् प्रत्ययः, आकारः अवशिष्यते। ग्रामता आ,
यस्येति च इति अकारलोपः ग्रामत् आ ग्रामता इति मूलशब्दः प्रातिपदिकम् तस्मात् सुप्रत्यये हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल इति सूत्रेण सुप्रत्ययस्य लुक्लोपे ग्रामता इति रूपम्। एवमेवं बन्धुता एवमेवं बन्धूनां समूहः बन्धुता जनानां समूहः जनता जनानां समूहः जनता इति शब्दः जनता इति जनानां समूहः समानम्। वयम् इदानीम् अत्र तिष्ठामः।